व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अबलानः श्रीरमृतविशदैरंशुभः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य इज्ञणः सम्प्रसारणम् इति सूत्रस्य विचारः प्रचलति। तत्र विकल्पः स्थापितः किं वाक्यस्य सम्प्रसारणसंज्ञा भवति अथवा वर्णस्य। इज्ञणः इत्येतद् वाक्यं सम्प्रसारणसंज्ञं भवति इति इज्ञणः सम्प्रसारण इति सूत्रस्य अर्थः करणीयः, अथवा इज्ञो यणः स्थाने वर्णः स सम्प्रसारणसंज्ञा भवति एवं रूपेण तस्य अर्थः प्रतिपादनीयः। एवं तत्र विचारः जायते। भाष्यकारः प्रतिपादितवान् चेत् वाक्यस्य सम्प्रसारणसंज्ञा भवति तर्हि वर्णविधिः न सिद्ध्यति। वर्णस्य संज्ञा भवति चेत् तर्हि तत्र निर्वृत्तिः न भवति। तत्र निवृत्ति तत्र दुर्लभा इति भाष्यकारः प्रतिपादयति। यस्य संज्ञा कृते एवं रूपेण कश्चन विचारः सञ्जातः ह्यस्तने। अद्य स एव विचारः अग्रे वर्धते। अत्र वार्तिकम् अस्ति, यतो हि भाष्यकारः अत्र एकं दोषं दत्तवान् वर्णसंज्ञापक्षे। अथापि कथञ्चित् लभ्येत केनासौ यणः स्थाने स्यात् अनेन हि असौ व्यवस्थाप्यते तदितरेतराश्रयं भवति। इतरेतराश्रयाणि च कार्याणि न प्रकल्पन्ते। तात्पर्यम् इत्थमस्ति, यतो हि लोके इगेव नित्यं प्रयोगे वर्तते, तस्य यणस्थानिकत्वं शास्त्रम् अधिगम्य वर्तते। भावि संज्ञा विज्ञानं तु परिहान्तरा विधानस्य न तावत् तत्र उक्तं वर्तते। अस्मात् हेतोः अत्र यदा सम्प्रसारण संज्ञा स्यात् तदा तस्य विधानं स्यात्, यदा विधानं स्यात् तदा तस्य प्रसारण संज्ञा स्यात्। यतो हि यदा यणस्थाने इक् भवति तत्र सम्प्रसारण संज्ञा भवति, यदा सम्प्रसारण संज्ञा भवति तदैव यणस्थाने इक् भवति। अतएव एवं रूपेण तत्र अन्योन्याश्रयदोषस्य आपत्तिरायाति। तत्र वार्तिककारः एतस्मिन् विषये स्वकीयं समाधानं वदति। विभक्तिविशेषनिर्देशस्तु ज्ञापक उभय संज्ञात्वस्य। यतो हि यानि यानि सूत्राणि तत्तत् कार्यविधायकानि सन्ति तत्र कश्चन विभक्ति निर्देशः वर्तते, तो तेन निर्देशेनैव सर्वं समाधानं भवति इति तात्पर्यम् आगच्छति। यदयं विभक्ति विशेष निर्देशं करोति सम्प्रसारणात् परः पूर्वो भवति, सम्प्रसारणात् दीर्घो भवति, सम्प्रसारणस्य दीर्घो भवति, तो सम्प्रसारणात् परः पूर्वो भवति यत्र पंचमी विभक्ति, सम्प्रसारणस्य दीर्घो भवति अत्र षष्ठी विभक्ति, स्यङः सम्प्रसारणं भवति अत्रापि षष्ठी विभक्ति वर्तते। यथा कार्यं तथा शास्त्रेण तत्कार्यं बोध्यते। यतो हि अत्र वाक्यस्यापि कार्यं बोध्यते, वर्णस्यापि कार्यं बोध्यते। चेत् वर्णस्यैव कार्यं क्रियते तर्हि वाक्यस्य यत् कार्यं तन्न भवेत्। चेत् केवलं वाक्यस्यैव कार्यं क्रियते, वर्णस्य यत् कार्यं तन्न भवेत् इति कृत्वा उभयोः संज्ञा भवति इति भाष्यकारः अत्र प्रतिपादयति।
तत्र वार्तिककाररीत्या। अतएव भाष्यकारः तत् कथयति यदयं विभक्तिविशेषैः निर्देशं करोति संप्रसारणात् परः पूर्वः भवति। संप्रसारणात् यः परः तस्य पूर्वसवर्णः भवति। संप्रसारणस्य दीर्घः भवति, स्यङ्गः संप्रसारणं भवति, तेन ज्ञायते उभयोः संज्ञा भवति। तो यत्तावदा संप्रसारणात् परः पूर्वो भवति, संप्रसारणे दीर्घो भवति, तेन ज्ञायते वर्णस्य भवति, अर्थात् वर्ण संप्रसारण संज्ञा भवति। यतो हि संप्रसारणात् परः यः तस्य पूर्वसवर्णः भवति, संप्रसारण दीर्घः भवति। तो पूर्वसवर्णस्य पूर्वसवर्णरूपं यत् कार्यम् अथवा दीर्घरूपं यत् कार्यं तद्वाक्यस्य न भवितुमर्हति, वर्णस्यैव भवितुमर्हति कृत्वा वर्णस्य संज्ञा भवति। यद्यप्याः स्यङ्गः सम्प्रसारणं, स्यङ्गः तत्र सम्प्रसारण संज्ञा भवति, यः सम्प्रसारणं भवति तेन ज्ञायते यतो हि स्यङ्गः इति वाक्यं वर्तते। यद्यपि अत्र वाक्यं कथं स्यात्, केवलम् अत्र एकस्यैव स्वरूपं वर्तते, तर्हि वाक्यं कथं भवितुमर्हति स्यङ्गः इत्येवं केवलं। तो एक पदमपि वाक्यम् इत्यपि यतो अष्टौ प्रकाराः दत्ताः वाक्यस्य सन्ति वाक्यपदीये वाक्यकाण्डे, तत्र एकं पदं वाक्यम् इति एकं तत्र लक्षणं वाक्यस्य वर्तते। तरीत्या स्यङ्गः इति केवलं यत् पदं तद्वै वाक्यं भवितुमर्हति इति कृत्वा अत्र वाक्यस्य संज्ञा भवति इति भाष्यकारः अत्र प्रतिपादितवान्। एवं वक्तुं शक्यते। अत्र अनेकम् अर्थम् उद्दिश्य एकस्याः संज्ञायाः एकवाक्यतया विधातुं शक्यत्वात् अत्रावृत्तेः कः उपयोगः इति चिन्त्यम् इति। यद्यपि अत्र एतस्मिन् विषये तत्र नागेशः प्रतिपादयति, यतो हि तत्र कैयटस्य कथनं वर्तते उभयोः संज्ञा उभय संज्ञा तस्याः भावः उभय संज्ञात्वम् एव ऋण उभय संज्ञात्वम् इत्यस्य व्याख्यानं कृतवान्। तत्र तन्त्रावृत्त्या एकशेषाणाम् अन्यतमाश्रयेण उभयोः संज्ञा सिद्ध्यति। यतो हि ज्ञानः सम्प्रसारणं केवलम् एतदेव वाक्यं वर्तते, तत्र वाक्यस्य वर्णस्य वा उभयोः संज्ञा विज्ञानं कथं स्यात् इति शङ्का भवति। तत्र प्रतिपादयति तन्त्रावृत्त्या तन्त्रावृत्त्येकशेषाणाम् अन्यतमाश्रयेण, अर्थात् संप्रसारणम् इत्यत्र तत्र तन्त्रः क्रियते अथवा आवृत्तिः क्रियते अथवा एकशेषः क्रियते। एवं रूपेण कस्यचित् एकस्य आश्रयणेन उभयोः संज्ञा विधानं सिद्ध्यति इति वार्तिककारः कैयटः इत्थं प्रतिपादितवान्। किन्तु एतस्य खण्डनं विदधाति नागेशभट्टः। कथयति अनेकम् अर्थम् उद्देश्य क्या संज्ञायाः एकवाक्यता एव विधातुं शक्यत्वात्, अर्थात् तत्र एकवाक्यता क्रियते। तो एकवाक्यतया एव तत्र अनेकम् अर्थम् उद्देश्य एकस्याः संज्ञायाः एकवाक्यता विधातुं शक्यत्वात् अत्र आवृत्तेः आवश्यकता नास्ति एवं तत्र चिन्तितवान् तत्र नागेशभट्टः। एतस्मिन् विषये तत्र मदीयं यत् पुस्तकं वर्तते महाभाष्य तत्त्वविमर्शः, तत्र एवं भूताः सर्वेपि विषयाः तत्र चिन्तिताः सन्ति। यत्र कैयट नागेशयोः मत भिन्नता वर्तते, तो तस्मिन् ग्रन्थे अयं सर्वोऽपि विषयः तत्र प्राधान्येन विचारितः वर्तते। अतः विशेष जिज्ञासुभिः सः ग्रन्थः द्रष्टव्यः। अयं यः ग्रन्थः वर्तते एतस्य बहुवारं तत्र विचारः कृतः वर्तते। एतस्मिन् ग्रन्थे तत्र कैयट नागेशयोः यत्र यत्र वैमत्यं वर्तते तस्य सम्यक् विवेचनं कृतं वर्तते। सः ग्रन्थः सर्वैः अवलोकनीयः एतस्मिन् विषये। अत्र पुनः भाष्यकारः कथयति यद्यपि उभय संज्ञा विषये अत्र चिन्तनं वर्तते, तथापि भाष्यकारः अथवेत्यादिना कथयति अथवा पुनरस्तु वाक्यस्यैव। तो अत्र वाक्यस्य संज्ञा विधान विषये पूर्वं तत्र यः दोषः दत्तः स एव दोषः अत्र भाष्यकारेण स्मार्यते। संप्रसारण संज्ञा वाक्य संज्ञा चेत वर्णविधिः
अर्थात वर्ण विधि संप्रसारणात् परः पूर्वो भवति संप्रसारणे दीर्घो भवति यत् एवं भूतं वर्णोद्देशकं यत् कार्यं वर्तते तस्य कार्यसिद्धि कथं स्यात्। अत्र भाष्यकारः लौकिकेन उदाहरणेन समादधाति। सः कथयति नैष दोषः यथा काकात् जातः काकः शेनात् जातः शेनः एवं संप्रसारणात् जातं संप्रसारणम्। वाक्यस्य संज्ञा भवति यज्ञणः संप्रसारणं भवति। यदा इत्थम् उच्यते तदा संप्रसारणं किं भवति इकास्थाने विधीयमानः यः यण् स संप्राणसंज्ञां लभते। तो एतद् वाक्यस्य यदा भवति तदा संप्रसारणात् यत् जातम् अर्थात् संप्रसारण संज्ञा विधानात् किं भवति यणास्थाने इक् भवति। तो तस्य इकः अपि ग्रहणं संप्रसारण पदेन भवितुमर्हति वाक्यस्य संज्ञायां जातायामपि। यथा यः काकात् जायते सः काकः एव भवति, शेनात् यः जायते उत्पद्यते सोऽपि शेनः एव कथ्यते। एवं संप्रसारणात् यः निष्पन्नः भवति सोऽपि संप्रसारण पदेनैव गृह्यते। एवं तत्र यदा तत्र किं स्यात् यदा अत्र पूर्वसवर्णे विषये तत्र चर्चा भवति तत्रापि तस्यैव ग्रहणस्य संप्रसारणात् परः पूर्वो भवति संप्रसारणस्य दीर्घो भवति। तो संप्रसारणात् यत् जातं वर्तते तस्यैव अत्र पूर्वसवर्ण विषयेपि ग्रहणं भविष्यति दीर्घ विषयेपि ग्रहणं भविष्यति। फलतः अत्र वाक्यस्य संज्ञा विधानेपि न कश्चन दोषः। एवं रूपेण समाधानम् अत्र भाष्यकारेण अत्र दत्तम्। अतएव कथयति येनैव हेतुना एकः काकः तेनैव हेतुना अपरोपि एवं रूपेण तत्र विधानं दृश्यते। एकं समाधानम् अत्र जातम्। अत्र अपरमपि समाधानं भाष्यकारः प्रस्तौति। अथवा दृश्यन्ते हि वाक्येषु वाक्यैकदेशान् प्रयुञ्जानः पदेषु पदैकदेशान् वाक्येषु तावद् वाक्यैकदेशान् प्रविशपिण्डीं प्रविशतर्पणम् इति पदेषु पदैकदेशान् देवदत्तः दत्तः सत्यभामा भामेति एवं यहाँ संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य इति एतस्य वाक्यस्य अर्थे संप्रसारणात् संप्रसारणे इत्येष वाक्यैकदेशः प्रयुज्यते। ते निर्वृत्तस्य विधिं विज्ञास्यामः संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य। अत्र इत्थमस्ति यत् अथवेत्यादिना भाष्यकारः कथयति अत्र लोके तथा यतोहि शास्त्रमपि लोकात् व्यतिरिक्तं न भवति। शास्त्रेपि तादृशः विचारः आगच्छति यः लोके विद्यमानः वर्तते। यथा अत्र प्रविशपिण्डीम् इति एतद् वाक्यं प्रविशतर्पणम् इति वाक्यं तत्र केवलं प्रविश इत्युक्ते अथवा पिण्डीम् इत्युक्ते अथवा तर्पणम् इत्युक्तेपि प्रविशपिण्डीं प्रविशतर्पण इति सम्पूर्णस्य वाक्यस्य बोधः लोके दृश्यते। एवं तत्र सम्पूर्णं वाक्यं केवल एके पदेनैव भवति। अतएव एक तिङ्गमपि वाक्यम् आख्यातं वाक्यम् इति रूपेण तत्र भर्तृहरिः वाक्यलक्षणे कथितवान्। यतोहि लोके तथा दृश्यते केवल एकं पदं वाक्यमपि भवति। तो अत्र वाक्यस्य विषये केवलं तत्र एकदेशस्य एकभागस्य एकस्य पदस्य प्रयोगेपि सम्पूर्णस्य वाक्यस्य लाभः जायते। एवमेव पदेषु पदैकदेशान् प्रयुज्यते। यथा देवदत्तः दत्तः सत्यभामा भामा केवलं भाम इति कथनेन सत्यभामायाः बोधः भवति। तत्र दत्त इति कथनेन देवदत्तस्य बोधः जायते। अत्र एवं तत्र प्रयोगः चलति लोके प्रसिद्धः भवति।
अत्र वस्तुतः संप्रसारण शब्दः संप्रसारण निर्वृत्तपरः वर्तते। अत्र संप्रसारणस्य दीर्घवते अर्थात संप्रसारणात् परः दीर्घः भवति, पूर्वरूपः पूर्वसवर्णः भवति। तो अत्र संप्रसारणात् यद् दत्तं वर्तते, संप्रसारणाच्च इति सूत्रमस्ति। तो संप्रसारण निर्वृत्तात् इति तस्य स्वरूपं सर्वस्वरूपं वर्तते। तो तस्य एकदेशः कः भवति? संप्रसारणम् इति पदं भवति। तो एवं संप्रसारणस्य दीर्घः यत्र भवति तत्रापि संप्रसारणस्य इति शब्दः यत्र वर्तते तस्य मुख्यतः संप्रसारण निर्वृत्तस्य इति स्वरूपं तस्य वर्तते। तो तत्र एकदेशस्य प्रयोगः वर्तते। संप्रसारण निर्वृत्तस्य इत्यस्थाने संप्रसारणस्य इति वर्तते। संप्रसारण निर्वृत्तात् इत्यत्र संप्रसारणात् इति रूपं वर्तते। अतः तेन संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य एतद् अनयोः ग्रहणं भवति संप्रसारणात् संप्रसारणस्य इति पदेन। यतो पदैकदेशेन तत्र संपूर्णस्य पदस्य ग्रहणं भवति। तत्र संपूर्णं पदं भवति संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य। प्रयोगः वर्तते सूत्रे तत्र संप्रसारणात् संप्रसारणस्य, तेन ग्रहणं भवति। तथापि कोऽपि न दोषः। अत्र एकं चिन्तनम् अत्र करणीयं भवति। यदा अथवेत्यादिना भगवान् भाष्यकारः यथा काकात् जातः काकः शेनात् जायते शेनः एवं रूपेण संप्रसारणं यत्तत् संप्रसारणात् जातं संप्रसारणं तस्मात् परः पूर्वो भवति तस्य दीर्घो भवति। यदेतत् समाधानम् अत्र प्रस्तुतवान् तर्हि पुनः अथवेत्यादिना अन्यत् समाधानं कथं प्रस्तुतवान्? किमपि एतस्मिन् समाधाने कुत्रापि दोषो वा वर्तते अथवा केवलं सामान्यतैव अत्र विचारं कृतवान्? तदा उच्यते वस्तुतः अत्र संप्रसारणात् जातः यत् संप्रसारणं भवति तत्र संप्रसारणत्वं तु सामान्येन न भवति, अपि तु संप्रसारणत्वारोपः भवति तत्र। तो संप्रसारणत्वारोपात् तत्र संप्रसारणं जायते इति भाष्यस्य तत्र आशयः भवितुमर्हति। तो साक्षात् प्रयोगः नास्ति, तत्र आरोपित प्रयोगः वर्तते। अतः साक्षात् प्रयोग प्रदर्शनाय भाष्यकारः अथवेत्यादिना अन्यत् समाधानं तत्र भाष्यकारेण उक्तं वर्तते। तेन अत्र तथा विचारः सञ्जातः। अत्र एवमेव अत्र विचारः तत्र भाष्यकारेण कृतः वर्तते। किन्तु अत्रापि भाष्यकारः कामपि अरुचिं प्रस्तूय तत्र अनुक्तैव अरुचिम् अनुक्तैव अथवा इत्यादिना अन्यत् समाधानं प्रस्तौति। सः कथयति अथवा आह अयं संप्रसारणात् परः पूर्वो भवति संप्रसारणस्य दीर्घो भवति न च वाक्यस्य संप्रसारण संज्ञां सत्याम् एष इन्द्रियसा उत्पन्नः नापि एतयोः कार्ययोः सम्भवोऽस्ति तत्र वचनात् भविष्यति। तात्पर्यं किम्? अत्र पदेषु पदैकदेशान् वाक्येषु तावत् वाक्यैकदेशान् इति विचारेण अत्र संप्रसारण शब्दः यत्र यत्र वर्तते सः मुख्यतया संप्रसारण निर्वृत्तस्य वाचकः वर्तते। संप्रसारण निर्वृत्तात् संप्रसारण निर्वृत्तस्य इति विषये संप्रसारणात् संप्रसारणस्य इति कथनं वर्तते इति यत् समाहितं भाष्यकारेण तदपि उचितं नास्ति। कथम् उचितं नास्ति? तत्र तावत् पदैकदेशस्य वाक्यैकदेशस्य प्रयोगार्थं तथा कल्पना करणीया भवति। अत्र तु कश्चन एवं भूतः उपायः स्यात् येन तत्र तादृशी भिन्न कल्पना न करणीया स्यात्। यतो वाक्यैकदेशस्य तत्र प्रयोगः साक्षात् प्रयोगः नास्ति, एवं रूपेण तथा वक्तुं शक्यते। तेन अत्र तथा कल्पनमपि उचितं न प्रतीयते इति कृत्वा अथवेत्यादिना
तृतीयं विकल्पं प्रस्तौति भाष्यकारः। स कथयति वास्तवं तत्र संप्रसारणात् परः भवति, पूर्वो संप्रश्न दीर्घो भवति। तो यदा वाक्यस्य संज्ञा क्रियते तदा संप्रसारणात् परः पूर्वो भवति, संप्रसारणात् दीर्घो, संप्रसारणात् दीर्घो भवति। अनयोः उपपत्ति न भवितुमर्हति। तर्हि किं स्यात्? संप्रसारणाच्च यत् सूत्रं वर्तते, दीर्घविधायकं यत् सूत्रं वर्तते, तयोः वैयर्थ्यं स्यात्। तो तयोः वैयर्थ्यात् किं स्यात्? तत्सूत्रं तत्र स्वकीय विषये सामर्थ्यात् वर्णस्य संज्ञां विधास्यति। तो सूत्र सामर्थ्यस्य परिकल्पना तो कर्तुं शक्यते, अन्यत्रापि क्रियते। एतत् वचन सामर्थ्यात् इत्थं भवति, एतत् सूत्र सामर्थ्यात् इत्थं भवति। यतोहि स्वविषये तत्र निरवकाशः विधिरपवादः इति कृत्वा अवादत्वात् तस्य विधानं तथा भवति, सामर्थ्यकल्पनस्य तात्पर्यमित्थं जायते। तो तत्र वचनात् भविष्यति, अतएव वचनस्य विषये कल्पना अत्र जायते। यथा तत्र उच्यते तत्र ब्राह्मणशतं भोज्यताम् इत्युक्ते सामर्थ्यात् संख्येयाः ब्राह्मणाः भोज्यन्ते। यतोहि संख्येया नाम शतसंख्याका एव ब्राह्मणः भोजनीयाः, तत्र अधिकाः न भोजनीया भवति। एवं अत्रापि संप्रसारणात् इत्युक्ते वाक्यार्थेन पौर्वापर्याभावात् तत्फलस्य वर्णस्य अत्र प्रतीति संप्रसारणपदेन भवति। अतः वाक्यस्य संज्ञा विधानेपि न कश्चन दोषः एवं रूपेण भाष्यकारः प्रतिपादयति। अत्र प्रथमः विकल्पः वाक्यस्य भवतु, वाक्यविषये दोषः अनन्तरं वर्णस्य भवतु, वर्णविषये दोषः अनन्तरम् उभयोर्भवतु। पुनः एकम् एकं पक्षमादाय विचारः भगवान् भाष्यकारेण क्रियते। तेन पूर्वं विचारः सञ्जातः यद् वाक्यस्य भवतु तस्य विषये ये दोषाः समागताः तेषां समाधानं भगवता भाष्यकारेण विहितम्। अधुना पुनः कथ्यते भाष्यकारेण अथवा पुनरस्तु वर्णस्यैव संज्ञा भवतु। ननु चोक्तं वर्णसंज्ञा चे निर्वृत्तिः नैष दोषः इतरेषाश्रय मात्रम् एतत् चोदितम्। अत्र वस्तुतः मुख्यः दोषः कः आगतः? अनुन्याश्रय दोषः। भाष्यकारः कथयति यः अनुन्याश्रय दोषः अत्र दत्तः वर्तते तस्य समाधानं तु स्वतः एव भवति। कथं भवति? सर्वाणि च इतरेतराश्रयाणि एकत्वेन परिहृतानि सिद्धं तु नित्यशब्दत्वात्। सर्वे शब्दाः सिद्धाः नित्याः वर्तन्ते। तो शब्दानां नित्यत्वात् तत्र इक अपि सिद्धं वर्तते, यण् अपि सिद्धं वर्तते। यणः स्थाने कृतः यः इक सोऽपि सिद्धः वर्तते। अतः अत्र संप्रसारणस्य अत्र एवं नास्ति। यणः स्थाने विधीयमानः यः इक तदेव तस्य संप्रसारणसंज्ञा भवति यदा यणः इक् भवति। तत्र केवलं बुद्धिः क्रियते। तो बुद्धिविधानमपि तथैव भवति। शब्दस्य नित्यत्वात् यणः स्थाने इक् बुद्धिः क्रियते। यदेव यण तत्र यण संधि विषये अत्र इका स्थाने यण बुद्धिः क्रियते। तो एवं बुद्धिकरणमेव भवति सर्वत्र। तो तर्हि यण स्थाने या इक् बुद्धिः क्रियते तस्य संप्रसारण संज्ञा भवति। एवं वाक्ये तत्र वर्णस्यापि संज्ञा विधाने कश्चन दोषः न जायते। अत्र भाष्यकारः तत्र एतस्मिन् विषये चिन्तयति। नेदं तुल्यम् अन्यैः इतरेतराश्रयैः न तत्र किंचित् उच्यते अस्य स्थाने ये अकारैक औकाराः भाव्यन्ते ते वृद्धि संज्ञा भवन्ति। अर्थात इतरेतराश्रय विषयेपि काचन भिन्नता वर्तते। यथा तत्र वृद्धिरादैच्, तो अत्र वृद्धिराजैः वृद्धिरेच् इति भवति। अस्य स्थाने ये आकारैकवरा भाव्यन्ते तेषां ते वृद्धि संज्ञा भवन्ति। एवं रूपेण तथा भवति। इह पुनः उच्यते इगयो यणः स्थाने वर्णः स्वसंप्रसारण संज्ञा भवति।
तत्र तु भिन्ना स्थितिः वर्तते। अर्थात यावत् इकः स्थाने यणः स्थाने इक न भवति तावत् संप्रसारणसंज्ञा न भवितुमर्हति। संप्रसारणसंज्ञा यदा भवति तदैव इकः स्थाने यणः स्थाने इक् भवति। तो संप्रसारणसंज्ञायां जातायां यणः स्थाने इक् भवति। तत्र यणः स्थाने विधीय यदा इकः विधानं भवति तदा तस्य संप्रसारणसंज्ञा भवति। एवमेव अनुनाश्रय दोषः आपतत्येव। नित्यस्य शब्दस्य सत्त्वेपि तस्य समाधानं कथं भवितुमर्हति इति प्रश्नः। भाष्यकारः कथयति भवतु न, यदा एवं वर्तते तदापि समाधानं वर्तते। एवं तर्हि भावनीयं संज्ञा विज्ञास्यते। अत्र भावनीय संज्ञा, यद्यपि अत्र यणः स्थाने कृत क्रियमाणः यः इक् वर्तते तस्य संप्रसारण संज्ञा पूर्वं नास्ति। अतः तत्र विधानं कथं स्यात्? यतोहि इगणः संप्रसारणम् इकः यणः स्थाने विधीयमानः इक् संप्रसारण संज्ञा स्यात् इत्युच्यते। तो संप्रसारण स्यात् संप्रसारण संज्ञा स्यात्। अत्र इकः स्थाने यणः स्थाने इक् विधानं कदा भविष्यति? यदा संप्रसारणं भवति। तो संप्रसारणवे तावत् असिद्धं वर्तते। कथं तत्र यणः स्थाने इक् स्यात् इति तत्र प्रश्नः। भाष्यकारः कथयति एवं तर्हि भावनीयं संज्ञा विज्ञास्यते। कथं विज्ञास्यते? एतस्मिन् विषयेपि तत्र लोकः एव चिन्तनीयः। लोके तावत् एवं भूतः व्यवहारः कश्चन दृश्यते। कञ्चित् तन्तुवायवाः अस्य सूत्रस्य शाटकं वै। कश्चन एवं भूता जना तन्तुवायस्य समीपे गच्छति, कथयति च एतत् सूत्रं मया निर्मितं वर्तते, एतस्य शाटकं वै इति। सः पश्यति नाम विचारयति। यदि शाटकः न वातव्यः अथवा वातव्यः न शाटकः, शाटको वातव्यश्चेति विप्रसिद्धम्। यतोहि यः तत्र शाटकार्थी सः कथयति शाटकं वै, अस्य सूत्रस्य शाटकं वै। यदि शाटकः वर्तते एव तस्य तत्र वातनस्य आवश्यकता नास्ति। चेत् तस्य वातनस्य आवश्यकता वर्तते तर्हि शाटकः न भवति। शाटकोऽपि वर्तते तस्य वातनमपि करणीयं। कथं तत्र एतत्तु विप्रतिषिद्धं वर्तते, विरुद्धकथनं वर्तते। किन्तु सः विचारयति भावने खलु अस्य संज्ञा अभिप्रेता। स मन्ये वातव्यः यस्मिन् नुते शाटक इत्येतत् भवति। अर्थात यस्य वस्तुनः निर्माणानन्तरं तस्य तादृशं स्वरूपं सिद्ध्यति तस्य विषये पूर्वमेव कथनं जायते। एवमेव यथा तत्र कश्चन भवति घटं मे कुरु प्रयोक्षय, एवं रूपेण तत्रापि भावनी संज्ञा विज्ञानं जायते। यतोहि मृत्तिकया यदा घटस्य निर्माणं तदैव तत्र घटस्य इति स्वरूपं जायते। पूर्वं घटं कुरु इति स्वरूपं कथम् आगच्छति? एवमेव अत्रापि ज्ञातव्यं वर्तते। तथैव अत्रापि अर्थात् प्रयोगस्थलेपि एवमेव यहापि सः यणः स्थाने भवति यस्य अविनिर्वृत्त संप्रसारणम् इत्येष संज्ञा भविष्यति। सः इक् अर्थात् यणः स्थाने भवति यस्य अभिनिर्वृत्तस्य अर्थात यणः स्थाने अभिनिर्वृत्तस्य जातस्य संप्रसारण इत्येषा संज्ञा भविष्यति। तस्मिन् विषये एतत् चिन्तनं वर्तते। तो एतद् यत् समाधानं वर्तते तद् उचितं प्रतिभाति। यतोहि भावनी संज्ञायाः विचारः तत्र भाविन्याः संज्ञायाः विचारः तावत् लोके तथा दृश्यते व्यवहारे, तस्य व्यवहारस्य अत्रापि शास्त्रेपि गृह्णात् एतादृशं समाधानम् अत्र भवितुमर्हति। अत्रापि भाष्यकारः अन्यत् समाधानं प्रस्तौति। अथवा इजादि प्रवृत्तिर्यजादि प्रवृत्तिश्चैव हि लोके लक्ष्यते। यजाद्युपदेशात् तु इजादि निवृत्ति प्रसक्तः प्रयुज्यते च पुनर्लोकाः इष्टम् उक्तम् इति ते मन्यामहे अस्य स्थाने इमम् इकं प्रयुञ्जते इति तत्र असाध्यो हि मतस्य शास्त्रेण
साधुत्वम् अन्वाख्यायते किति साधुर्भवति ङीति साधुर्भवति इज्ञणः सम्प्रसारणम्। भाष्यकारः अत्र मुख्यं समाधानं प्रस्तौति अथवेत्यादिना। कथयति लोके स्थितिर्द्विधा दृश्यते, इजादि प्रवृत्तिरपि भवति यजादि प्रवृत्तिर्भवति। तत्र यथा इष्टम् इति भवति, यागः इति भवति, उक्तम् इति भवति, वापः इति भवति। तो यागः वापः इत्यत्र यजादि प्रवृत्तिः दृश्यते, इष्टम् उक्तम् इत्यत्र इजादि प्रवृत्तिः दृश्यते। यजाद्युपदेशात् इजादि निवृत्तिः प्रसक्तात् तत्र यथा लोके इष्टम् उक्तम् इति भवति। तो अनेन तत्र स्वीक्रियते यत् यस् अस्य यणस्थाने इमं इकं प्रयुञ्जते, अस्य यणस्थाने इमं इकं प्रयुज्यते। तत्र असाधु अभिमतस्य शास्त्रेण साधुत्वम् अन्वाख्यायते। तत्र कस्मिन् विषये इजादि प्रवृत्तिः साधु भवति, कस्मिन् विषये यजादि प्रवृत्तिः साधु भवति, तत्र समाधानं भवति। किति साधुर् अर्थात इजादि प्रवृत्ति किति साधुर्भवति ङीति साधुर्भवति। तात्पर्यं किम् अस्ति? किन्तु ङीत् प्रत्यये परे एव संप्रसारणस्य विधानं जायते। तो किति साधुर्भवति अर्थात यजादि प्रवृत्ति विषये इजादि प्रवृत्तिः किति विषये साधुर्भवति ङीति विषये साधुर्भवति। एवं रूपेण अत्र विचारः कश्चन सम्यक् रूपेण अत्र संजातः। भगवान् भाष्यकारः तत्र सम्यक्तया समाहितवान्। यत्र इजादि प्रवृत्तिश्चैव लोके लक्ष्यते, यजादि उपदेशात् इजादि प्रवृत्तिः इजादि निवृत्तिः प्रसक्ता एवं रूपेण प्रयुज्यते तथा लोकेपि तथा प्रयोगः जायते। तो अत्रापि किंचित् तत्र विचारणीयं वर्तते। भावनी संज्ञा विज्ञानस्य यत् समाधानं पूर्वं भाष्यकारेण समाधानस्य कथनं यज्जातं भगवता भाष्यकारेण तत् पुनः कथमम् अथवेत्यादिना तत् अन्यत् समाधानं कथितम्। एतस्य किं कारणम्? भाष्यकारः कथयति यतोहि अत्र भावनी संज्ञा करणेपि तत्र अत्र शब्दानाम् अनित्यत्वं प्रसज्यति। भावनी संज्ञा विधानमपि तावत् यद्यपि लोके तथा दृश्यते तथापि शास्त्रे तथा प्रयोगः न करणीयतो हि तत्र शास्त्रे तु यस्य संज्ञा तत्तत् शास्त्रेण विहिता वर्तते तेन संज्ञावाचक पदेनैव तस्य ग्रहणं भवति। भावनीं संज्ञाम् आदाय तादृशं ग्रहणं न भवति शास्त्रे। संप्रसारणिति कथनेन किति ङीति प्रत्यये परे यणस्थाने विधीयमाना ह्यः इक् स एव संप्रसारण पदेन गृह्यते इति शास्त्रे भवति। एवं नास्ति तस्य पूर्वमेव ज्ञातं स्यात्। अतः भाष्यकारः अत्र एवं रूपेण समाधानम् अन्यत् समाधानं तत्र प्रस्तुतवान्। तो तदेव समाधानं वस्तुतः सम्यक् वर्तते। अतएव एतदेव समाधानं भाष्यकारेण सर्वस्य विचारस्य अनन्तरं तत्र दत्तं वर्तते। अतएव तत् साधु अस्ति। इत्थं यज्ञणः सम्प्रसारण विषये एवं विचारः समागतः। अधुना आद्यन्तौ टकितौ इति सूत्र विषये विचारः प्रस्तूयते। तो टित् कितौ यस्योक्तौ तस्य क्रमादद्यन्तावयोस्तः इति एतस्य सूत्रस्य अर्थः वर्तते। एतत् सूत्रं प्रायः सर्वैः अधीतं वर्तते, प्रसिद्धं च अस्ति। तो एतस्य सूत्रविषयेपि अत्र कश्चन विचारः भवति। स च विचारः कः इति तावत् भवति। टित्कितो यस्योक्तस्य क्रमाद्यन्तावयोस्तः। तो एतत् सूत्रस्य अयम् अर्थः यः सरलरीत्या अस्माभिः
लघु सिद्धांत कौमुदी ग्रंथात् सिद्धांत कौमुदी ग्रंथात् अष्टाध्यायी ग्रंथात् तत्र गृह्यते अस्माभिः तस्य अर्थस्य सिद्धि कथं भवति तावत् अयं पक्षः विचारणीयः वर्तते। भाष्यकारः सम्यक्तया एतस्य सूत्रस्य विषये तत्र विचारं प्रस्तौति। भाष्यकारः कथयति समास निर्देशोऽयम् आदिश्च अन्तश्च इति आद्यन्तौ टश्च कश्च इति टकौ टकौ च तौ इच्च इति इतौ टकौ च तौ इतौ इति टकितौ एवं रूपेण अत्र समासः कश्चन विद्यते। उभयत्र समासः आद्यन्तो इत्यत्रापि समासः टकितौ इत्यत्रापि समासः। अतएव भाष्यकारः कहते समास निर्देशोऽयम्। अत्र एतस्य ज्ञानं कथं स्यात्? यः टित आदौ भवति कित अन्ते भवति। यतो हि आद्यन्तौ टकितौ इत्यनेन टकाटितः टितः विधानम् आदौ भवति आद्यवयवत्वेन भवति कितः विधानम् अन्तावयवत्वेन भवति। एतस्य ज्ञानं कथं स्यात्? कः एवं भूतः नियमः येन एतादृशं ज्ञानं स्यात् यत् टितः आद्यवयवत्वेन विधानं कितः अन्त्यावयवत्वेन विधानं भवति इति। तत्र एतस्य ज्ञानं न भवति। अतएव कः आदि कः अन्तः एतस्य किं तात्पर्यम्? अर्थात् कस्य विधानम् आद्यवयत्वेन भवति कस्य विधानम् अन्त्यावयत्वेन भवति एतस्य ज्ञानं न भवति। क्यों? तत्र यथा अजा विधनौ देवदत्त यज्ञदत्तौ तो अजा च अविच इति अजावि धनं च इति धने अजावि धने ययोः तौ अजावि धनौ देवदत्त यज्ञदत्तौ देवदत्तस्य यज्ञस्य देवदत्त यज्ञदत्तौ। अत्र एतद् ज्ञानं न भवितुमर्हति अनेन वाक्येन यत् अजा देवदत्तस्य धनम् अविः यज्ञदत्तस्य धनम् आहुष्वित् अजा यज्ञदत्तस्य धनम् अवि देवदत्तस्य धनम् इति एतस्य ज्ञानं न भवति। केवलं वाक्यप्रयोगेण एव न कश्चन एवं भूतः नियमः येन तस्य निश्चयः स्यात् इति। अतएव भाष्यकारः कथयति तद्यथा अजाविधनौ देवदत्त यज्ञदत्त इत्युक्ते तत्र न ज्ञायते कस्याजा धनं कस्यावयः इति। तो लोक व्यवहारे अत्र क्रम व्यवस्था न सिद्ध्यति अपितु शास्त्रेणैव कथं स्यात् कथम् एतस्य अर्थस्य प्रतीतिः स्यात् एतस्य विषये किञ्चित् चिन्तनीयम् इति भाष्यकारः विचारयति। किन्तु एतस्य समाधानं कथं भवितुमर्हति? भाष्यकारः समाधाति यद्यपि तावल्लोके एष दृष्टान्तः दृष्टान्तस्यापि तु पुरुषारम्भो निवर्तको भवति। भाष्यकारः कथयति दृष्टान्ति शब्दस्य अर्थः कः भवति? दृष्टः अन्तः निश्चयः यस्य स दृष्टान्तः यस्य दर्शनं निश्चितं वर्तते सः दृष्टान्तः भवति। तत्रापि लौकिक परीक्षको यत्र बुद्धिसाम्यं स दृष्टान्तः अर्थात् लौकिकः अपि तं विषयं जानाति परीक्षकः अर्थात् विद्वान् अपि तं विषयं जानाति तो उभयोः यत्र दृष्टिसाम्यं भवति सः दृष्टान्तः उदाहरणं वा भवितुमर्हति। तो यद्यपि लोके एवं भूतः प्रयोगः कुत्रापि तथा न दृश्यते भवति। यथा कुत्रापि एवं भूतः प्रयोगः भवति यथा तत्र शास्त्रे यथा संघमनोदेशः समानमिति सूत्रेण व्यवस्था भवति तथा तत्र लोके नास्ति।
तत्र निवर्तकः कः भवति? दृष्टान्तस्यापि तु पुरुषारम्भः निवर्तकः भवति। अर्थात् पुरुषारम्भः पुरुषस्य यत् कार्यं तत्र तत्र कार्यं तस्य निवर्तकं भवति, तत्र समाधानं भवति तेन। अत्र प्रश्नः भवति, अस्ति वा कश्चित् पुरुषारम्भः? अत्र पुरुषारम्भः कथमपि एवं भूतः वर्तते येन अत्र समाधानं स्यात्। तदा भाष्यकारः अस्ति अस्ति समाधानं। किमस्ति? कः अस्ति? संख्यातानुदेशो नाम। संख्यातानुदेशः अर्थात येन क्रमेण तत्र उद्देश्यं वर्तते तेनैव क्रमेण विधेयमपि स्यात् इति तात्पर्यं वर्तते। तो संख्यातानुदेशो नाम इत्येव उक्तं वर्तते। कौ पुनष्टकितौ आद्यन्तौ भवतः तदा उच्यते यतो हि टकितो इत्युक्तेपि टकितौ इत्यनेन प्रत्ययस्यापि ग्रहणं भवति, आदेशस्यापि ग्रहणं भवति, आगमस्यापि ग्रहणं भवति। तत्र टित् प्रत्ययाः अपि सन्ति, कित् प्रत्ययाः अपि सन्ति। यथा चरेष्टा अत्र टित् प्रत्ययः, एवमेव तत्र कित् प्रत्ययोऽपि भवति, एवमेव तत्र तथैव आगमाः अपि टित् कित् पित् भवन्ति, टित् कित् मित् आगमाः सन्ति। एवमेव तत्र आदेशाः अपि एवं भूताः सन्ति। तो कथम अत्र ज्ञानं स्यात् कि यत् टकितो इत्यनेन कयोः ग्रहणं जायते? भाष्यकारः कथयति आगमौ इत्याह। आगमौ इति इत्युच्यते तत् कथन आगमं नाम उपजन, अर्थात तत्र वृद्धिर्भवति। यथा तत्र कश्चन आगमः क्रियते तर्हि तस्य वृद्धिर्जायते, उपजनः भवति। तो उपजनस्य विधानेन किं स्यात्? शब्दस्य यत् नित्यं स्वरूपं वर्तते तस्य हानिर्स्यात्। अतः भाष्यकारः कथयति युक्तं पुनर्यन्नित्येषु आगमानुशासनं नाम स्यात्। अर्थात तत्र नित्येषु शब्देषु आगमानुशासनं किं युक्तम् अस्ति? अर्थात युक्तं नास्ति। कथम? नित्येषु च नाम शब्देषु कूटस्थैरविचालिभिर्वर्णैर्भवितव्यमानपायोपजन विकारिभिः आगमश्च नाम अपूर्वः शब्दोपजनः। भाष्यकारः प्रतिपादयति यत् नित्येषु शब्देषु आगमानुशासनं युक्तं नास्ति। कथम? यतो हि नित्याः शब्दाः कथं भवन्ति? कूटस्थाः। तत्र यादृशं स्वरूपं तेषां वर्तते तदेव सर्वदा भवति। तत्र कुत्रापि तेषां चलनं न भवितुमर्हति। अविचालिभिः वर्णैः, अर्थात ते वर्णाः कुत्रापि न गच्छन्ति, तत्रैव सर्वदा तिष्ठन्ति तस्मिन् शब्दे। एवमेव अनपायोपजान विकारिभिः, तस्य अपायः, अपायः विश्लेषः, तस्मात् शब्दात् तस्य वर्णविशेषस्य वा तत्र अपायः न भवति। एवमेव उपजनम्, उपजनं नाम तत्र वृद्धिः, वृद्धिरपि न भवति। विकारिभिः, विकारः आदेशः, विकारोऽपि न भवति। यदा तत्र शब्दाः कूटस्थाः न स्युः, अविचालिनः न स्युः, अनपायाः न स्युः, अनुपजनाः न स्युः, अविकारिणः न स्युः, तर्हि तस्य शब्दस्य नित्यत्वमेव नश्येत, अनश्येत्। अनेन ज्ञायते यत् अत्र आगमः कीदृशः? तत्र अपूर्वः शब्दोपजनः। अतः आगम विधाने सति शब्द नित्यत्ववादस्य हानि स्यात्। फलतः आगम विधानम् उचितं नास्ति, न च भवितुमर्हति। तेन किं करणीयम्? भाष्यकारः तस्य सम्यक् समाधानं विदधाति। सः कथयति अथ युक्तं यन्नित्येषु शब्देषु आदेशाः स्युः। अत्र
आदेशः भवितुमर्हन्ति। आदेशो नाम किम्? अत्र आदेशां नाम एवं नास्ति, तत्र आदेशस्य यत् एतम् इमं शब्दं तत्र पृथक्कृत्य दूरीकृत्य तस्य स्थाने तत्र अन्यः शब्दः तत्र विधातव्यः एवं नास्ति, अपि तु बुद्धिर्भवति तादृशी। एतस्य विषये अयं प्रयोगः करणीयः, यथा सुधी उपास्य इत्यस्य प्रसंगे सिद्ध्युपास्यः इति बुद्धिः करणीयः, एवं रूपेण तत्र तादृशं विधानं भवति। बाढं युक्तं शब्दान्तरैः भवितव्यं, तत्र शब्दान्तरात् शब्दान्तरस्य प्रतिपत्तिर्युक्ता, अर्थात अत्र शब्दान्तरैः भवितव्यम्। अत्र एकस्य शब्दस्य स्थाने अपरस्य शब्दस्य बुद्धिः करणीया भवति। तो शब्दान्तरात् शब्दान्तरस्य प्रतिपत्तिः नाम ज्ञानं भवितुमर्हति, अतः तत्र कश्चन न दोषः। तर्हि किं जातम्? अर्थात तत् टकितौ अत्र तत्र आगमत्वेन अनयोः ग्रहणं न भवति। तर्हि केन रूपेण भविष्यति? अत्रापि आपत्तिः आयाति। भाष्यकारः कथयति आदेशास्तर्हि मे भविष्यन्ति, एते आदेशाः भविष्यन्ति। तत्र आदेशाः एवं भविष्यन्ति एते, तत्र वर्णस्थानिकाः आदेशाः एते न स्युः, अपि तु अनागमकानां सागमकाः, अर्थात आगम रहितं यत् पदं तस्य स्थाने सागमकं यत् पदं तस्य बुद्धिः करणीया, एवं रूपेण तत्र भवति। अत्र प्रश्नः भवति अनागमकानां सागमकाः भवन्ति इति भवतः कथनं यत् वर्तते, तस्य प्रतिपत्तिः कथं स्यात्, ज्ञानं कथं स्यात्, प्रक्रिया का भवेत्? अत्र कश्चन एकदेशी समादधाति संज्ञाधिकारोऽयम् आद्यन्तौ चेह संकीर्त्येते टकार ककारौ इतौ उदाह्रियेते तत्राद्यन्तयोः टकार ककारौ इतौ संज्ञे भविष्यतः। अर्थात टकार ककारौ अत्र उदाह्रियेते, तत्र आद्यन्तयोः टकार ककारौ इतौ संज्ञे भविष्यतः। तो आद्यन्तयोः अर्थात तत्र आदि विषये, तत्र आदि विषये तत्र टकारस्य स्थितिः भविष्यति, अन्त विषये ककारस्य स्थितिः भविष्यति, ते इतौ संज्ञे भविष्यतः, तेषाम् इत् संज्ञा भवति। तत्र यथा आर्धातुक शेड् बलादेः इति सूत्रं वर्तते, अत्र डकारस्य इत् संज्ञा भविष्यति। तो अत्र उपस्थितं भवति आदिरिति, तेन अकारादिः आदेशः भविष्यति, इकारादिः आदेशः भविष्यति, तेन इकारादिः आदेशः भविष्यति। अत्र अर्थात् तत्र यथा आर्धातुक शेड् बलादे इति वर्तते, तत्र आदिः इत्यस्य तत्र स्थितिः भवति, अत्र इट् भवति। इट् भवति नाम अत्र इकारादिः आदेशः भवति, एवं रूपेण तथा विधानं स्यात्। तो अत्र उच्यते यत् आर्धातुक शेड् बलादेः इति संपूर्ण सूत्रं वर्तते। तो एतस्य संपूर्ण सूत्रस्य का आवश्यकता? केवलम् इट् इत्येव सूत्रं भवेन्नाम, एतावदिः सूत्रम् इट् इति, कथं पुनर्यथा सूत्रेण इकारादिः आदेशः लभ्यः? अत्र केवलम् इट् इति कथ्यते चेत् तर्हि इकारात् तत्र इडेव तस्य विधानं वर्तते, तर्हि इकारादिः आदेशः कथं तत्र स्यात्? भाष्यकारः समाधात् लभ्यो इत्याह। कथं? बहुव्रीहि निर्देशात् लभ्यः। कथं बहुव्रीहि भवति? अत्र बहुव्रीहि निर्देशोऽयम् इकारः टः आदिः अस्य, अत्र ट इत्यस्य आदिरित्यर्थः। तो इकारः टः आदिः अस्य एवं भूतः आदेशः भवति, अर्थात बलादि आर्धातुका यः वर्तते स इकारादिः भवति, इट् इत्यस्य तात्पर्यं जायते। बलादिः आर्धातुकः यः भवति सः इकारादिः भवति इति इट् इति पदेन ज्ञायते। एवम् एव तत्र यदा तुक् भवति तत्रापि यः आदेशः सः तकारादिः
करणीयः एवं रूपेण तादृशं तकारान्तः करणीयः एवं रूपेण भवति। जैसे ह्रस्वस्य पितृके तुक् इत्यनेन, तो अत्र यत् वर्तते ह्रस्वः सः तकारान्तः करणीयः एवं रूपेण तत्र बुद्धिः भवति। यद्यपि अत्रापि काचन शंका भवति, यद्यपि तावत् अत्र एतत् शक्यते वक्तुम्, इह तु कथं लुङ् लङ् लृङ् षडुदात्तः इति, यत्र अशक्यम् उदात्तग्रहणेन अकारः विशेषयितुम्। अत्रापि कश्चन विचारः आगच्छति। भाष्यकारः एतस्य समाधानं प्रस्तौति। यतो हि अत्र अट् इति वर्तते। अट् इत्यस्य किं भवति? यत् लुङ् लङ् लृङ् षु उदात्तः, अर्थात यस्मात् धातोः लुङ् लकारः लङ् लकारः लृङ् लकारः, तेषु तत्र सः प्रकृतिः अर्थात लुङन्तः लङन्तः लृङन्तः यः शब्दः वर्तते सः अकारादिः भवति इति अस्थान्यादेशभावेन स्वरूपं स्यात्। तो अकारादिः भवति इति तु भवितुमर्हति, किन्तु तत्र यः अकारः सः उदात्तः भवेत् इत्यस्य ज्ञानं कथं भवितुमर्हति इत्यपि तावत् विचारणीयं वर्तते। तत्र अशक्यम् उदात्तग्रहणेन अकारः विशेषयितुम्। तर्हि कः दोषः स्यात्? तत्र को दोषः? अंगस्य उदात्तत्वं प्रसज्येत, अर्थात यत् संपूर्णम् अंग भवति यस्मात् लङ् लकारस्य लुङ् लकारस्य लृङ्कारस्य विधानं जायते, तादृशः लुङन्तः लङन्तः लुङन्तः लृङन्तः यः शब्दः वर्तते तस्य आदिः उदात्तः स्यात् एवं भूत विधानेन, तदा उच्यते नैष दोषः। त्रिपदोऽयं बहुव्रीहि, तत्र वाक्य एव उदात्त ग्रहणेन अकारः विशेष्यते, अर्थात वाक्ये एव वाक्ये एव उदात्त ग्रहणेन अकारः विशेष्यते। अकारः उदात्तः आदिः अस्य एव रूपेण स्यात्। अकारः उदात्तः आदिः आद्यवयवः यस्य तादृश विधानम् अत्र भवति। तेन अत्र यः अकारः विहितः भवति स उदात्तः सन् एव विधीयते एवं रूपेण कश्चन विचारः भगवता भाष्यकारेण अत्र प्रदत्तः। तत्रापि आड्जादीनामिति आड् विधानस्य या व्यवस्था वर्तते तस्य किं स्वरूपं स्यात्, तस्य स्थितिः का भविष्यति इत्यस्मिन् विषयेपि भूयान् विचारः वर्तते। तस्मिन् विषये अन्यस्मिन् दिने तत्र विचारः भविष्यति। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु भारतं, जयतु संस्कृतम्।